नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। मौखिकाभ्यासतः आरम्भं कुर्मः। भानुमती मुरळी, श्रूयते can वा? you श्रूयते भगिनि। Can I start now? Yes, please. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। माहेश्वरसूत्राणि अयेवुण् दृलत् एयोङ् अयौज् हयवरट् लण् ञमङणनं झबै घडघष् जबगडदश् खफ चठ थ चट तव कपै शशसर् हल् इति माहेश्वराणि सूत्राणि। स्थानयत्नविवेकः अकुहविसर्जनीयानां कण्ठः इचुयशानां तालो ऋटुरषाणां मूर्धा नुतुलसानां दन्ताः उपोपद्मानीयानाम् ओष्ठौ ञमङणनानां नासिका च वेदैतोः कण्ठतालो ओदौतोः कण्ठोष्ठम् पकारस्य दन्तोष्ठम् जिह्वामूली यस्य जिह्वामूलम् नासिकानुस्वारस्य च। यत्नः द्विधा आभ्यन्तरः बाह्यश्च आद्यः पञ्चधा स्पृष्ट ईषत् स्पृष्ट ईषद्विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् ईषत् स्पृष्टम् अन्तस्थानाम् ईषद्विवृतमूष्मणाम् विवृतं स्वराणां ह्रस्वस्य वर्णस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतमेव बाह्यप्रयत्नस्तु एकधा विवारः संवारश्वासो नादो घोषो घोषो अल्पप्राणो महाप्राण उदात्तानुदात्त स्वरितश्चेति खरो विवाराश्वासा अघोषाश्च हषः संवारा नादाघोषाश्च वर्गाणां प्रथम तृतीय पञ्चमायणश्चाल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः पादयो मावसाना स्पर्शाः यणो अन्तस्थाः शल ऊष्माणः अचस्वराः इक्ख इति कथाभ्यां प्रागर्धविसर्गसदृशो जिह्वामूलीयः इफ्फ इफ्फ इति पफाभ्यां प्रागर्धविसर्गसदृश उपध्मानीयः अम् अह इत्यचः परावनुस्वार विसर्गौ। धन्यवादाः। सम्यक् उक्तम्। धन्यवादाः। श्रीनाथ महोदय। नमस्ते महोदय, श्रूयते वा? श्रूयते। स्वरसन्धि प्रकरणम् इको यणचि येचो यवा यावः वान्तो इ प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृति धातौ वा सुप्यापि शलेः औतोंशसोः एङि पररूपम्
ओमाङ्गोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडिते डाचि अकः सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसि ङसोश्च ऋत उत् ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हसि च वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके ङिति च दीधि वे वीटां हलोऽनन्तराः संयोगः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदुदेद्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उयः उ ईदूतौ च सप्तम्यर्थे दाधाघ्वदा आद्यन्तवदेकस्मिन् सम्यक् ओम बहु सम्यक् महोदय धन्यवाद सम्यक् उच्चारणम् भुवनेश्वरी भगिनी नमस्ते भगिनी हा अथ हल संधि प्रकरणं स्थोचुनाचुः ष्टुनाष्टुः न पदान्तात्तोरणां दोषी शात् यरोनुनासिकेनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलां झषि अभ्यासे चर्च खरि च वावसाने अणो प्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भो पूर्वस्य झयो होन्यतरस्यां षष्ठोटि हलो यमां यमि लोपः झरो झरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् अथ ऋत्व विसर्ग आगम प्रकरणानि मतुवसोरु सम्बुद्धौ छन्दसि अत्रानुनासिक पूर्वस्य तु वा आतोटि नित्यम् अनुनासिकात् परोऽनुस्वारः समसुटि पुमखय्यं परे नश्चव्य प्रशान उभयथर्क्षु दीर्घादटि समानपादे नृन्त्वे स्वतवान् पायौ कानां रेडिते ढोढे लोपः रोरि खरवसानयोर्विसर्जनीयः रोसुपि भो भगो अघो अपूर्वस्य योषि व्योर्लघु प्रयत्नतरशाकटायनस्य लोपशाकल्यस्य ओतोगार्ग्यस्य उनि च पदे हलि सर्वेषां मोनुस्वारः नश्चापदान्तस्य झलि मो राजिसमक्वौ हेमपरे वा न परेणः णो कुक्टुक् शरि डसि धुट् नश्च शितुक् ङमो ह्रस्वादचि ङमु नित्यं मय उनो ओ वा विसर्जनीयस्य सः षट्परे विसर्जनीयः वा शरि कुप्पो कप्पौ च सोपदादौ येन शः नमस्पुरसोर्गत्योः इदुदुपधस्य चाप्रत्ययस्य सम्यक् भगिनी धन्यवादः सम्यक् उक्तं धन्यवादः धन्यवादः विसर्गसन्धिप्रकरणम् अनुवर्तयामः अद्य अस्य अन्तिमः पाठः किञ्चिदंशः अत्र अवशिष्टः अस्ति ततः पूर्वम् अस्माकं मूलं चित्रं पश्यामः चेत् अत्र प्रायः सर्वाणि कार्याणि अस्माभिः इदानीम् अवगतानि सन्ति सामान्यतः पदान्ते सकारः श्रूयते तस्य सकारस्य ससजुषोरुः इत्यनेन ऋत्वं विधीयते तत एव प्रायेण आरम्भः भवति कदाचित् तु
पदे एव रेफः भवति, रेफान्तः शब्दः, अथवा अन्येन केनचिदादेशेन साक्षात् रेफः विधीयते। उभयविधस्यापि रेफस्य खरि अवसाने च विसर्गः भवति। इदमेकमेव सूत्रं येन विसर्गोत्पत्तिः भवति, स च विसर्गः अवसाने भवति। संहिताभावे अवसानम् इति स्वीक्रियते, पदान्ते रेफस्य विसर्गः भवति, अथवा खरिपरे विसर्गः भवति। यदा अवसाने विसर्गः इति वदामः तदा तु विसर्गरूपेणैव तिष्ठति। यदा तु खरिपरे विसर्गः भवति तस्य चतुर्विधं कार्यम् अग्रे सम्भवति। सामान्यतः विसर्जनीयस्य सः इत्यनेन सकारादेशः विधीयते। शर्परे विसर्जनीयः वा शरी इत्यनेन विसर्गस्य स्थाने विसर्गः शर्परे खरि क्ष इत्यादिषु विसर्गः एव भवति, अन्यत् किमपि न भवति। शरिपरे तु विकल्पेन विसर्गस्य विसर्गः पक्षे विसर्जनीयस्य सः इति सकारः। कुपोः कहपौ च इत्यनेन कखयोः परयोः जिह्वामूलीयः पफयोः परयोः उपध्मानीयश्च विधीयते। तेन सह विसर्गः अपि पाक्षिकः भवति। तस्य अपवादत्वेन सत्वं षत्वं च सोपदादौ इणश्रः इत्यादिभिः सूत्रैः विधीयते। So this whole section covers khari pare. So if the repha, or if we are talking about a khar varna following, we always have a visarga, and visarga gets modified. In this whole section, it does not matter whether you are getting this repha or this visarga from an original repha or from rutva. It is all the same. There is no distinction. Once you come to visarga, further it does not matter whether you are looking at a visarga derived from repha or from rutva for these karyas. रुभिन्नस्य रेफस्य रोः उभयोरपि एतानि कार्याणि समानरीत्या एव भवन्ति। खरवसानयोर्विसर्जनीयः इत्यारभ्य अग्रे यानि यानि कार्याणि उच्यन्ते तानि कार्याणि सर्वेषामपि भवन्ति, सर्वविधस्यापि रेफस्य। ततः पूर्वं तु यत्र कार्यमस्ति तत्र अस्माभिः ज्ञातव्यं भवति सः रोः रेफः वा अथवा भिन्नः वा इति। किमर्थम् इति चेत् यदि रुः भवति तर्हि तत्र अतोरोरप्लुतादप्लुते हसि च इत्येताभ्यां सूत्राभ्याम् उत्वं विधीयते। उकारादेशः अग्रे गुणः पूर्वरूपम् इति। इदमपि स्मर्तव्यम्। अद्य पुनः अस्मिन् विषये एव अग्रे पठामः। एतत् सूत्रद्वयमपि षष्ठाध्याये अस्ति। So these two sutras will override any other possible sutras which are conflicting, right? अद्य पुनः अस्य विषये एव विस्तरेण पश्यामः। किन्तु अन्यानि सर्वाणि सूत्राणि अपि असिद्धकाण्डे त्रिपाद्यां सन्ति इत्यतः, including रोरि, including भो भगो अघो अपूर्वस्य योषि, अन्यानि सर्वाण्यपि कार्याणि त्रिपाद्यां सन्ति। अतः उत्वदृष्ट्या असिद्धानि भवन्ति। यत्र यत्र सन्देहः भवति उत्वं वा अन्यत् किमपि वा इति सन्देहः, तत्र उत्वमेव भवति, अन्यत् कार्यं न भवति। अन्यत् कार्यम् इति चेत् भो भगो अघो अपूर्वस्य योषि इत्यनेन यकारादेशः रोः भवति। तस्य यकारस्य अग्रे लोपः, लोपशाकल्यस्य इत्यनेन अचिपरे विकल्पेन लोपः, ओतोगार्ग्यस्य इत्यनेन नित्यं लोपः, अथवा हलिसर्वेषां हलिपरे नित्यं लोपः भवति। अपि च रोरि इति सूत्रेण रेफस्य रेफे परे लोपः भवति। लोपे कृते झटिति ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन पूर्वं विद्यमानस्य अण् वर्णस्य अ इ उ एतेषां त्रयाणां दीर्घः भवति।
अतः लोपः दीर्घश्च इति कार्यद्वयमस्ति, सूत्रद्वयमस्ति, किन्तु मिलित्वा एव प्रवर्तते इत्यतः एकं कार्यम् इति अत्र निर्दिष्टमस्ति। एतावद् अस्माभिः अवगतम् इति मन्ये। अद्य एकम् अत्यन्तं मुख्यं सूत्रं, यद्यपि अत्र अस्य अपेक्षा नास्ति, वस्तुतः अत्र अस्य सूत्रस्य प्रवृत्तिः न भवति, तथापि व्याकरणशास्त्रे पाणिनीयव्याकरणे मूलभूत अंशेषु एकं भवति विप्रतिषेधः इति। So clarifying here, we don't use vipratishedhe param karyam in this particular context because of Tripadi, but he is introducing it because it is one of the key concepts of Vyakarana. Atyantam mukhyam asti vipratishedah iti, ataha asya avagamanam atyantam mukhyam bhavati. So not for this context, but we apply vipratishedah in a lot of contexts in Vyakarana. So like asiddha, vipratishedah is one of the concepts which you should be very familiar about in relation to Vyakarana. Vipratisheadhe param karyam iti sutram, anuvrittihi kaapi nasti, paribhasha sutramidam vipratisheadhe param karyam bhavati. Vastutah bahu saralam. Vipratishedah nama kaha इति चेत् तत्र सूत्रार्थे उच्यते तुल्य बल विरोधः। तुल्य बल विरोधे सति परं कार्यं भवति। अत्र अंशद्वयम् अस्माभिः ज्ञातव्यम्। तुल्य बल विरोधः नाम कः, परं कार्यं नाम किम् इति ज्ञातव्यम्। परिभाषा सूत्रं भवति। परिभाषा नाम अनियमे नियमकारिणी। यत्र अनियमः भवति, किं कर्तव्यं, यथा आदेः कर्तव्यं वा अन्त्यस्य कर्तव्यं वा इति सन्देहः भवति चेत् तत्र अलोन्त्यस्य आदेः परस्य इत्यादि परिभाषाः यथा भवन्ति, एवम् इदं सूत्रं करणीयं वा अपरं सूत्रं करणीयं वा इति द्वयोः सूत्रयोः प्रवृत्तिविषये यदा सन्देहः भवति तदा इदं सूत्रम् उपयुज्यते। विप्रतिषेधः इत्यस्य अर्थकथनं भवति तुल्य बल विरोधः इति। तुल्यं नाम समानं, बलं नाम शक्तिः, तुल्य बलयोः विरोधः, विरोधः अत्र स्पर्धा इति। So very loosely translated, so it means a conflict between two sutras of equal strength. Tulya bala virodha. Virodha is a conflict between what? Between two sutras which have tulya bala, equal strength. Vyakarana shastra drishtya balam nama kim, tulyam balam katham bhavati iti asmabhihi jnatavyam bhavati. Tadarthameva atra vivaranam diyate. Anyatranyatra labdhavakashayoh एकत्र प्राप्तिः तुल्य बल विरोधः इति। अस्य विवरणम् अग्रे यदा उदाहरणं पश्यामः तदा ज्ञायते। परं कार्यम् इत्यस्ति, इदं तु सरलं। परं नाम लेटर् इत्यर्थः। वयं जानीमः अष्टाध्याय्यां सूत्राणि क्रमशः निवेशितानि सन्ति, प्रत्येकं सूत्रस्य संख्या भवति। पूर्वं परं, पूर्वं नाम अष्टाध्यायी सूत्रपाठे यत् सूत्रम् आदौ उच्यते तत् पूर्वसूत्रं भवति, यत्तु तदपेक्षया पश्चादुच्यते तत् परं सूत्रम्। So in the order of the अष्टाध्यायी, न तु कौमुदी क्रमः न वा लघु कौमुदी क्रमः, अष्टाध्यायी क्रमः एव आश्रयणीयः। अष्टाध्यायी क्रमे पूर्वं परं, प्रथमाध्याये किञ्चित् सूत्रमस्ति, द्वितीयाध्याये किञ्चित् सूत्रमस्ति चेत् द्वितीयाध्यायस्य सूत्रं परं सूत्रं भवति। द्वितीयाध्याये प्रथमपादे किञ्चित् सूत्रं, द्वितीयपादे किञ्चित् सूत्रं चेत् द्वितीयपादे विद्यमानं सूत्रं परं भवति।
So it can be just one number greater. So if you take, say, 311 and 312, 311 is Purva Sutram, 312 is Parasutram. Tatra Bahu Dure Bhaved iti Kopi Niyamah Nasti. Even between two adjacent sutras, you can have Purva and Para. So a Para Sutra is that which comes later in the Ashtadhyayi. Tat bhavati param karyam nama parasutrena yat karyam bodhyate tadeva karyam bhavati iti anena sutrena uchyate. Yatra dvayoho sutrayoho vipratishedah asti tatra parasutrasya pravrittihi bhavati. Kintu etat ज्ञातुं विप्रतिषेधः नाम कः इति ज्ञातव्यम्. So vipratished is not a simple conflict. It is a very specific type. Tulya bala virodhah. Tulya balam नाम किम्? अन्यत्र अन्यत्र लब्धावकाशयोः एकत्र प्राप्तिः. कथम् इति एकम् उदाहरणं पश्यामः. एतत् सूत्रद्वयमपि न ज्ञायते, किन्तु अर्थः सरलः, अतः अवगन्तुं प्रयत्नं कुर्वन्तु. सुपि च इति एकं सूत्रमस्ति. सप्तमाध्याये तृतीयपादे शतोत्तरं द्वितीयं सूत्रम्. कः अर्थः इति चेत् यञादि सुप् प्रत्यये परे अदन्तस्य अङ्गस्य दीर्घः भवति इति सूत्रार्थः. सुप् प्रत्ययः ज्ञायते. सु औजस् अम् औक्षस् इत्यादि 21 प्रत्ययाः सन्ति. तेषु प्रत्ययेषु यञ्यादि, यञ् इति प्रत्याहारः हयवरट् यकारादारभ्य ञमगणनं झभन्य ञकारपर्यन्तं ये वर्णाः सन्ति ते यञ् वर्णाः. सो ते वर्णाः आदौ भवेयुः. तादृश सुप्रत्ययः अस्ति चेत् दीर्घः भवति इत्युच्यते. बहु सरलम् उदाहरणं पश्यामः. राम शब्दः अग्रे भ्याम् इति प्रत्ययः. भ्याम् इति सुप्रत्ययः. ताभ्यां भिस् ङेभ्यां भ्यस् ङसीभ्यां भ्यस् तिसृषु विभक्तिषु भ्याम् इति प्रत्ययः अस्ति. प्रत्ययस्य आदौ भकारः अस्ति झभन्य. सः भकारः यञ् इति प्रत्याहारे अन्तर्भवति. अतः ययादौ सुप्रत्यये परे शब्दस्य दीर्घः भवति. रामाभ्याम् इति रूपं भवति. इदं तु एकं सूत्रं. सुपि च इति सूत्रम्. तत् समीपे एव अपरं सूत्रमस्ति. वस्तुतः अग्रिममेव सूत्रं. सप्तमाध्याये तृतीयपादे शतोत्तरं तृतीयं सूत्रं. बहुवचने झल्येत् इति. किमुच्यते? बहुवचने झलादिसुप्रत्यये एत्वं नाम एकारादेशः भवति. सुप् प्रत्ययः कीदृशः? झलादिः. झल् वर्णः आदौ भवेत्. बहुवचन प्रत्ययः अपि भवेत्. एवमस्ति चेत् तत्र एकारादेशः भवति. उदाहरणं रामेषु. राम सु इत्यस्ति. रामशब्दात् सु प्रत्ययः. अत्र सु इति सुप् प्रत्ययः झलादिः. सकारः झल् वर्णः. अपि च बहुवचन प्रत्ययः ङी ओस् सुप्. सप्तमी विभक्तौ बहुवचन प्रत्ययः अस्ति सु. बहुवचने झलादि सुप्रत्यये अत्र अङ्गस्य एकारादेशः भवति. अत एव रामेषु. अग्रे षत्वं भवति. रामेषु इति भवति. तद् भिन्नम्. इदानीम् इदं सूत्रद्वयं पश्यामः. अन्यत्र अन्यत्र लब्धावकाशयोः. अत्र रामाभ्याम् इत्यत्र सुपि च इत्यनेन दीर्घः भवति. रामेषु इत्यत्र तु
सुपि च इत्यस्य प्रसक्तिरेव नास्ति. There is no possibility of applying supi cha to ramesu. Why? There is no yanyadi pratyaya. Sakaraha yai varnah nasti. Ataha yanyadi supratyayah nasti ityataha atra rama su ityatra supi cha ityasya prasaktihi nasti. So this example is an example only for bahuvachane jhalyet. You cannot apply supicha here because the conditions are not satisfied. एवमेव रामाभ्याम् इत्यत्र दीर्घः भवति. अत्र बहुवचने झल्येत् इत्यस्य प्रसक्तिः नास्ति. किमर्थं? बहुवचनं न, भ्याम् इति द्विवचनप्रत्ययः अस्ति. झलादिः इति सत्यं, किन्तु द्विवचनप्रत्ययः. अतः रामाभ्याम् इत्यत्र सन्देहः नास्ति. You don't have a doubt. You can apply only supicha. You cannot apply bahuvachane jhalyet. For Rama su, you cannot apply supicha. You can only apply bahuvachane jhalyet. So supicha ityasya avakashah Rama bhyam ityatra bhavati. बहुवचने झल्येत् इत्यस्य अवकाशः राम सु इत्यत्र भवति. अन्यत्र लब्धावकाशयोः सूत्रयोः. So two independent examples. एतयोः एकत्र प्राप्तिः विप्रतिषेधः इत्युच्यते. इदमेव तुल्यबलम्. तुल्यबलं नाम किम्? Each sutra has an independent example of its own where the other sutra does not intrude. That is tulya bala. एकस्य सूत्रस्य एकमेव उदाहरणं स्यात्, अपरस्य बहूनि उदाहरणानि भवेयुः. तत्र अस्माकं तात्पर्यं नास्ति. It is not a question whether both of them have equal number of examples. Just one example each. उभयोः सूत्रयोः एकैकं स्वतन्त्रम् उदाहरणं भवेत्. तदा एव विप्रतिषेधः भवति. सर्वत्रापि उभयोः सूत्रयोः प्राप्तिः अस्ति चेत् सः विप्रतिषेधः नास्ति. एकस्मिन् स्थले सुपिच इत्यस्य स्वतन्त्रम् उदाहरणं भवेत्, अपरस्मिन् बहुवचने झल्येत् इत्यस्य. इदमेव व्याकरणशास्त्रे तुल्यबलम् इत्युच्यते. इदं सूत्रद्वयं तुल्यबलं. किमर्थं? सुपिच इत्यस्य उदाहरणं भवति रामभ्यां, बहुवचने झल्येत् इत्यस्य रामसु. परस्परसङ्करः नास्ति. इदानीं रामभ्यस् इति उदाहरणं स्वीकुर्मः चेत् एतत् तृतीयं स्थलम्. अत्र किं भवति? सुपिच इत्यस्य प्रसक्तिः भवति. किमर्थं? ययादि. अत्रापि भकारः अस्ति. भकारः यञ् वर्णः. अतः ययादि सुप्रत्ययः अपि अस्ति. अतः सुपिच इत्यस्य अवकाशः अस्ति. अत्र बहुवचने झल्येत् इत्यपि भवति. किमर्थं? बहुवचनप्रत्ययः ङेभ्यां भ्यस्. चतुर्थी विभक्तौ पंचमी विभक्तौ च बहुवचनप्रत्ययः अस्ति भ्यस् इति. झलादि अपि अस्ति. अतः अत्र बहुवचने झल्येत् इत्यस्यापि प्रसक्तिः भवति. अयं तुल्यबलविरोधः. अत्र विरोधः नास्ति, अत्रापि विरोधः नास्ति. रामभ्यस् इत्यत्रैव विरोधः. तुल्यबलयोः द्वयोः सूत्रयोः एकत्र प्रसक्तिः. रामभ्यस् इति एकस्मिन् स्थले उभयोः प्रसक्तिः यदा भवति तदा अनेन सूत्रेण किमुच्यते? विप्रतिषेधे परं कार्यम्. इदानीं सूत्रसङ्ख्या द्रष्टव्या. 102, 103. किं परं सूत्रं? बहुवचने झल्येदिति परं सूत्रम्.
अतः रामेभ्यस् परं कार्यमेव भवति। एकारादेशः भवति रामेभ्यस् ससजुषोरुः खरवसानयोर्विसर्जनीयः रामेभ्यः रामाय रामाभ्यां रामेभ्यः इति रूपं सिद्ध्यति। अवगतम्? अयमेव विप्रतिषेधः तुल्यबलविरोधः। तुल्यबलम् इत्युक्ते उभयोः सूत्रयोः स्वतन्त्रम् एकैकम् उदाहरणम्। तयोः सूत्रयोः एकस्मिन् उदाहरणे प्राप्तिः विरोधः। अयमेव विप्रतिषेधः। यत्र विप्रतिषेधः अस्ति तत्र परं कार्यं भवति इति अनया परिभाषया उच्यते। So this is one of the most important conflict resolution techniques of the Ashtadhyayi. Okay, so Panini himself has created a system where there are a lot of cases where it is possible that we feel both sutras are applicable. Then one of the means of deciding is vipratishedhe parankaryam. Idam ekameva na anyani api bahuni santi para nitya antaranga ityadi kintu idam pradhanyena upayujyate. Anyadekam udaharanam pashyamah. Ekam kshanam, please excuse me for one moment. युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इति एकं सूत्रमस्ति। सूत्रस्य पूर्णार्थः नापेक्ष्यते। युष्मद् शब्दः यत्र अस्ति तत्र मध्यमपुरुषः भवति इति अनेन सूत्रेण उच्यते। बहु सरलं, वयं जानीमः। यूयं गच्छथ, त्वं युवां यूयं, गच्छसि गच्छथः गच्छथ। यूयं युष्मत् शब्दः अस्ति, अतः तत्र मध्यमपुरुषः भवति। एवमेव अपरं सूत्रमस्ति अस्मद्युत्तमः। अस्मद् शब्दः यत्र अस्ति तत्र उत्तमपुरुषः भवति इति अनेन सूत्रेण उच्यते। वयं गच्छामः, उभयं ज्ञायते। तत्र वयं गच्छामः इत्यत्र युष्मद्युपपदे इति सूत्रस्य प्रसक्तिः नैव भवति। किमर्थम्? अत्र युष्मत् शब्दः नास्ति। एवमेव यूयं गच्छत इत्यत्र अस्मद्युत्तमः इत्यस्य प्रसक्तिः न भवति, अतः अस्मद् शब्दः नास्ति। एवम् इदं तुल्यबलं सूत्रम् इत्युच्यते। युष्मद् अस्ति चेत् मध्यमपुरुषः, अस्मद् अस्ति चेत् उत्तमपुरुषः। यदा तु उभयम् अस्ति, यूयं वयञ्च, तदा किं करणीयम्? मध्यमपुरुषः वा उत्तमपुरुषः वा? अत्र युष्मद् शब्दः अपि अस्ति, अस्मत् शब्दः अपि अस्ति। अतः तत्र किं कुर्मः इति चेत् तत्र विप्रतिषेधे परं कार्यं भवति। तत्र अस्मद्युत्तमः इति परसूत्रम् अस्ति 105, 107। अतः विप्रतिषेधम् आश्रित्य तत्र उत्तमपुरुषः एव भवति। यद्यपि मध्यम युष्मद् अस्मद् उभयम् अस्ति, तथापि अस्मद् अस्ति चेत् उत्तमपुरुषः एव भवति। यूयं वयं च गच्छामः इति प्रयोगः भवति। एवञ्च बहूनि उदाहरणानि लभ्यन्ते विप्रतिषेधे परं कार्यम् इत्यत्र। ओके, इदानीं विप्रतिषेधः अपवादः कः भेदः इति अवगतमेव स्यात्। तत्र आद्गुणः इति उत्सर्गः, वृद्धिरेचि, क्षम्यताम्, तत्र इस् नाट् वृद्धिरादैच्, वृद्धिरेचि इति अपवादः। तत्र किमस्ति? यत्र यत्र अपवादस्य प्राप्तिः तत्र सर्वत्रापि उत्सर्गस्य प्राप्तिः भवति। सो अपवादस्य स्वतन्त्रम् उदाहरणं नैव भवति। So we call it an apavada
only when it does not have an independent example. तुल्य बलत्वं नास्ति तत्र. वस्तुतः उत्सर्गसूत्रं बहु प्रबलम् अस्ति, अपवादसूत्रस्य एकमपि उदाहरणं नास्ति. अत एव अपवादस्य बलवत्वं, निरवकाशत्वम् अपवादस्य बीजम्. अत एव तत्र अपवादप्रसङ्गे अपवादः एव भवति, अन्यत्र उत्सर्गः भवति. They are not independent of each other. किन्तु उत्सर्ग विप्रतिषेधे किं भवति? पूर्वसूत्रस्य किञ्चित् कार्यक्षेत्रं भवति, परसूत्रस्य किञ्चित् कार्यक्षेत्रं भवति, कदाचिदेव तयोः मेलनं. So the intersection is small. Both of them have independent examples of each other. So they have a range where only Purvasutra operates. There is a range where only Parasutra operates, and they have some overlap. Atra ayameva vipratisheधस्य कार्यक्षेत्रम् idameva atra param karyam bhavati. So in this intersection, if there is an intersection, the Parasutra will take precedence. So this, whenever we are analyzing two sutras, it is very important to know which kind of a relationship. Is the second sutra completely within the domain of the first, or is it only a partial overlap? Tada eva asmabhihi विप्रतिषेधो वा अपवादो वा इति निर्णेतुं शक्यते. अपवादः पूर्वं वा परं वा किं वा भवतु, तत्र संख्यायाः निर्बन्धः नास्ति, सर्वत्रापि अपवादः भवति. विप्रतिषेधे तु सामान्यतः परं कार्यं भवति इति निर्णयः. एतदेव न उत्सर्गापवादः इति एकम्, एवं विप्रतिषेधः इति अस्ति. इतोपि कानिचन सन्ति, अग्रे वयं यदा व्याकरणम् अग्रे पठामः तदा जानीमः. किन्तु इदं द्वयम् अत्यन्तं मुख्यं भवति. Two key concepts to understand conflict between two sutras. इदानीम् अस्माभिः एतत् सर्वं किमर्थम् अधुना अधीयते इति चेत्, अस्माकम् इदानीं सूत्रद्वयम् अस्ति. हषि च इति एकं सूत्रं. किमुच्यते हषि च इत्यनेन? अतः परस्य रोः, ह्रस्व अकारात् परस्य रोः उत्वम् उकारादेशः भवति हषि परे इति सूत्रार्थः. किमुदाहरणं? मनोमय इति स्वीकुर्मः. मनस्मय, तत्र ससजुषोरुः इत्यनेन रुत्वं भवति. मनर्मय, ह्रस्व अकारः, ततः परः रुः अस्ति, अग्रे हश्वर्णः अस्ति. अत्र हषि च इत्यनेन उत्वं भवति मनोमय, मन उमय इति भवति. रोरि इत्यपि सूत्रमस्ति, रेफस्य रेफे परे लोपः इति. तत्र पुनर्रोदिति इति स्वीकुर्मः चेत् तत्र किं भवति? रोरि इत्यनेन रेफस्य लोपः. अत्र हषि च इत्यस्य प्रसक्तिः नास्ति. रोरि इत्यनेन लोपे पुनः रोदिति, अग्रे दीर्घं कुर्मः चेत् पुनारोदिति इति. मनोमय हषि च इत्यस्य तु अत्र प्रसक्तिः नास्ति. किमर्थम्? अत्र रुः नास्ति, रुभिन्नः अयं रेफः. मनोमय इत्यत्र तु रोरि इत्यस्य प्रसक्तिः नास्ति. किमर्थम्? अत्र रेफः नास्ति, रेफाद् रेफे परे एव रोरि इत्यस्य प्रसङ्गः. एवं च तुल्यबलं सूत्रद्वयमस्ति. मनर्रथः इत्यत्र किं भवति इति प्रश्नः. मनर्रथ इति सकारस्य रुत्वम्. अत्र रुः अस्ति इत्यतः हश्वर्णः परतः अस्ति इत्यतः हषि च इत्यस्यापि प्रसक्तिः भवति. रेफात् रेफः परः अस्ति इत्यतः रोरि इत्यस्यापि प्रसक्तिः भवति. तुल्यबलविरोधः विप्रतिषेधः अस्ति. विप्रतिषेधे परङ्कार्यम् इति यदि वयं स्वीकुर्मः तदा किं भवति?
रोरि इत्यनेन लोपे कृते ढ्रलोपे दीर्घस्य पूर्वस्य दीर्घोणः इति दीर्घे मनारथः इति रूपं भवेद्वा इति प्रश्नः उत्तरं न. That is why the question mark. This is not the answer. This is why he is introducing Vipratishedhe Param Karyam to tell us that there is such a thing called Vipratishedha. If we use Vipratishedha here, Rory would win because it is the Parasutra. Paratvat Rory ityasya pravrittau Manarathah iti rupam syat iti apattihi na bhavati. कुतो न भवति? अत्र अष्टाध्याय्याः भागद्वयं वयं जानीमः. सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा. हषि च इति सूत्रं सपादसप्ताध्याय्याम् अस्ति. रोरि इति तु त्रिपाद्याम् अस्ति. पूर्वत्रासिद्धे नास्ति विप्रतिषेधः अभावादुत्तरस्य इति काचिदुक्तिः. किमुच्यते? त्रिपाद्यां विप्रतिषेधः न प्रवर्तते. विप्रतिषेध डस् नाट् ऑपरेट इन द त्रिपादी. किमर्थम्? अभावाद् उत्तरस्य. यदा तु द्वयोः सूत्रयोः परस्परं ज्ञानम् अस्ति तदा तत्र स्पर्धा भवति. सुपीच इत्यस्ति, बहुवचने झल्येद् इत्यस्ति. उभौ अपि स्पर्धां कुरुतः. तत्र पाणिनिना परकार्यस्य बलवत्वम् इति निर्णीतम्. किन्तु अत्र किमस्ति? हषि च इति सूत्रदृष्ट्या रोरि इति नास्त्येव. रोरि does not even exist. So हषि च does not accept to enter into a conflict. The conflict itself arises when there are two participants who recognize each other and who are willing to fight. Here हषि च does not recognize रोरि. यद्यपि रोरि इत्यस्य प्रवृत्तिः स्यात् असिद्धं भवति इत्यतः अत्र हषि च इत्यनेन उत्वमेव भवति. मन उ रथः मनोरथः. So between asiddha and vipratished, asiddha is stronger. So asiddha will hide the parasutra and therefore we cannot apply vipratished with the sutra of the tripadi. Tripadyam vipratishedah na bhavati. Parasutrasya asiddhatvat पूर्वसूत्रमेव प्रवर्तते इति तात्पर्यम्. अतः विप्रतिषेधः भवति वा इति संशयः पृष्टः. अस्मिन् प्रसंगे न भवति, अन्यत्र भवति. यदि सूत्रद्वयमपि सपादसप्ताध्याय्याम् अस्ति तर्हि विप्रतिषेधः भवति. तत्र परकार्यस्य प्रवृत्तिः भवति. किन्तु द्वयोः सूत्रयोः एकं वा उभयं वा त्रिपाद्याम् अस्ति चेत् तस्य असिद्धत्वात् पूर्वसूत्रस्यैव प्रवृत्तिः भवति इति निर्णयः. एवं च मनोरथः इत्यत्र मनस्रथ क्षम्यताम्, a lot of किमर्थं स्लाइड निर्माणवेलायां बुद्धिः कार्यं न करोति इति न ज्ञायते. मनस्रथः ससजुषोरुः इत्यनेन रुत्वं मन ऋ रथः. अग्रे हषि च इति उत्वं भवति. मन उ रथः. आद्गुणः इत्यनेन गुणे मनोरथः इति रूपम्. समानमेव उत्वं यकारादेशः. तत्रापि केनचित् पृष्टम्. यथा राम ऋ अपि इत्यत्र भो भगो अघो अपूर्वस्य योषि इत्यनेन यकारादेशः भवति वा अतोरोरप्लुतादप्लुते इत्यनेन उत्वं भवति वा इति प्रश्नः. तत्रापि समानम् उत्तरम्. यकारादेशस्य असिद्धत्वात् उत्वमेव भवति. Both these अतोरोरप्लुतादप्लुते and हषि च सपादसप्ताध्याय्यां सन्ति इत्यतः तयोरेव प्रसक्तिः भवति. यत्र अन्यानि सर्वाणि निमित्तानि सन्ति.
All conditions should be satisfied. So then if there is a clash, it is the Uttava which will happen. Okay. But Manar being Ru cannot take Rori. No, no, no. Roho api Rori iti bhavatyeva. Yatha Hari ramate iti drishtam. Hari r ramate. Tatra haris sasajushoruho iti harir. Tatra rutvam. Roho api Rori iti bhavati. Rori is common to both the repa derived from Rutva and normal repa. Rori does not make a difference. Rephasya rephe pare lopaha. Saha roh repha chedapi bhavati. So there is no this one. This means that Vipratishedha does not happen between any sutra pair in Tripadi, since a sutra there does not recognize any later sutra. Am I right? Correct. If both sutras are in Tripadi also, then the previous sutra will not recognize the later sutra, and therefore Vipratishedha will not happen with the Tripadi. I mean, if both sutras are in the Tripadi also. Ru Nasti is for Hashicha. There is somebody who is confused that Rori is not Ruhu Nasti. Ruhu Nasti iti tu Punarroditi. Hashicha ityasya pravrityartham rutvam apekshiyate. Punar ityatra Ruhu Nasti. Ataha Hashicha ityasya prasaktihi nasti. Rori ityasya manomaya ityatra prasaktihi nasti. Yatohi agre repha nasti. Atra rutvam ched bhavati. किन्तु अग्रे रेफः नास्ति अतः अत्र रोरी इत्यस्य प्रसक्तिः नास्ति. What is ruhu? Rutvam. The ru itself is tasajusho ruhu is ru. Okay. Seem to be a lot of confusions. Please go back and listen to Vipratishedha. Again, I'm sure it will be fun. अत्र वस्तुतः अग्रे इतोपि सूत्राणि सन्ति सुलोपः किन्तु समयः अतीतः. We have nearly the end of the class and I don't think we will be able to do those. We may need a special class. I am sorry. प्रायः बुधवासरे एकः वर्गः, शुक्रवासरे एव अन्तिमः वर्गः, किन्तु अद्यतनपाठः न समाप्तः. अतः अद्य अहम् अन्येषां प्रश्नानाम् उत्तरं दास्यामि. इतोपि कश्चित् भागः विद्यते अस्य पाठस्य, तद् अहं बुधवासरे पाठयामि. बुधवासरे पठामः, पुनः शुक्रवासरे वर्गस्य संक्षेपः. So there will be a special class only this Wednesday to cover the remaining portion of this class. अद्य अभ्यासः नास्ति. अभ्यासः तु मिलित्वा पाठस्य अन्ते एव अस्ति, किन्तु समयः अतीतः अपि च अयं विषयः पुनः प्रायः it needs some time to sink in. So we will stop here. There are many questions. I will try to answer some of the questions and then we will stop today's class. Then Purvatra Siddham operates only in Sapada Saptadhyayi. No. Vipratishedha operates only in Sapada Saptadhyayi. Vipratishedha Sapada Saptadhyayam eva bhavati, Tripadyam na bhavati. Purvatra Siddham iti tu Sapada Saptadhyayim prati Tripadi asiddha, Tripadyam api Purvam prati Param Shastram asiddham syat. Astu. अत्र यकारः लोपः तेषां विषये कश्चित् प्रश्नः अस्ति. बालास् गच्छन्ति इत्यत्र हलि सर्वेषाम् इति किमर्थं भवति, लोपशाकल्यस्य इति किमर्थं न भवति इति प्रश्नः. अपवादः भवति. हलि सर्वेषाम् इति लोपशाकल्यस्य इत्यस्य अपवादः. So please understand,
I think this is it is not very clear from the sutra itself, because see hali sarvesham ityanena kimuchyate yakarasya hali pare lopaha iti. यद्यपि अत्र हलि इति उच्यते वस्तुतः हश् एव अस्य प्रसंगः. Why? The first thing is हलि सर्वेषां needs yakara. यकारः कुत्र भवति? भो भगो अघो अपूर्वस्य योषि इत्यनेन अचिपरे अथवा हशिपरे यकारः भवति. भो भगो अघो अपूर्वस्य योषि अचिपरे यकारः भवति अथवा हशिपरे यकारः भवति. अचिपरे यः यकारः भवति तस्य लोपशाकल्यस्य इत्यनेन विकल्पेन लोपः भवति. हशिपरे यदा वयं चिन्तयामः लोपशाकल्यस्य इत्यनेन करणीयं वा हलि सर्वेषाम् इत्यनेन वा, हलि सर्वेषाम् इति अपवादसूत्रं भवति. अतः हलि सर्वेषाम् इत्यनेन नित्यमेव लोपः भवति. This sutra could as well have had हषि सर्वेषाम्, किन्तु अग्रे अनुवृत्तिः अग्रिमं सूत्रम् अस्ति मोनुस्वारः इति. मोनुस्वारः इत्यत्र हलि इति अपेक्ष्यते. So that is why Panini takes a shortcut and directly declares a hali in हलि सर्वेषां, किन्तु वस्तुतः तस्य प्रसक्तिः तु हषि एव भवति. लोपशाकल्यस्य इत्यस्य अपवादः. लोपशाकल्यस्य इत्यत्र अचि परे एव विकल्पेन लोपः, हलि परे हलि सर्वेषाम् इत्यनेन नित्यं लोपः. So this is not a case of asiddha. Even in Tripadi, apavada will override asiddhatva. We have seen it a number of times. Apavada sutram tu param asti chedapi tripadyam api asiddham na bhavati. Okay. Aparam ekam asit hestana abhyase vastutah mamaiva doshah tatra maya parivartanam kritam. I had changed it. The earlier version, I am very sorry, there was some problem. The earlier version had yakara with bho isha. Vastutah maya parivartanam kritam, kintu tatra aropanam na jatam. Bho isha ityatra bho bhago agho apurvasya yoshi ityanena yakaraha otogargyasya ityanena lopaha bhavati. So the question you have to change to bho isha. भो ईश इति भवति वस्तुतः, किन्तु सः लघु प्रयत्नः यकारः इत्युच्यते. यथा मया उक्तं लघुसिद्धान्तकौमुद्याम् एकं सूत्रं त्यक्तमस्ति व्योर लघु प्रयत्नतरः शाकटायनस्य इति. So भो ईश, where the yakara is pronounced lightly, it is not very clear. So in that context yakara is there. But since we are not studying that, for now, atra bho bhago agho apurvasya yoshi bhos isha iti bhavati. Sasajusho ruhu ityanena rutvam bhavati. Tataha bho bhago agho apurvasya yoshi ityanena yakaradeshaha. Punascha otogargyasya ityanena lopaha. Bho isha iti prashnaha. Is bho bhago the only sutra for yatvam? Yeah, that is what. There is one more which we have left, which is the vyor laghu prayatnataraha. Kintu tadeva. Astu atra tarhi samapayamaha. Budhavasare visheshavargaha bhavati. Punaha shukravasare api bhavati. Asmin saptahe eva. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. समयः समानः 6:30 same time on Wednesday.